नमस्कारः। नमो नमः। नमस्कारः। अद्यतनः अयं पाठः वस्तुतः एतदिदं पूर्वनियोजितं नासीत्। अविनाशवर्येण इदानीमेव उक्तं यत् कारकविषये एका कक्षा वर्तते, प्रचाल्यते किं भवता न उक्तम्। एवं पश्यामि अहं, तदनन्तरम् अहम् अनुमोदे। एवं तर्हि मन्ये अन्यत् परिचयादिकं तु अस्ति एव, नास्ति चेदपि नास्ति कापि समस्या। साक्षात् अहं अथवा वयं विषये प्रविशामहे। विषयस्तु अस्ति कारकः, कारकप्रकरणम् इति विषयः अस्ति। कारकस्य परिचयः करणीयः वर्तते। कारकं नाम किं तत् अवगन्तव्यम् अस्ति। मन्ये तत् विवृतमेव वर्तते अविनाशवर्येण। तथापि कारकम् इति करोति इति कारकं, that which does is कारक. The smallest definition of कारक, लघुतमा इयं व्याख्या कारक इति अस्य पदस्य। तद् यत् करोति, किं करोति, क्रियां करोति. That which does, what does it do? It does an action. Action is verb. कस्मिन्नपि वाक्ये एकं क्रियापदं भवति, यत्किमपि क्रियापदं भविष्यति। रामः आम्रं खादति। रामः आम्रं खादति। रामः खादति। खादति इति क्रिया। अदनम् अथवा खादनम् इति एषा क्रिया। इयं क्रिया केन क्रियते? इयम् अदनस्य क्रिया केन क्रियते? रामकृते हस्तेन क्रियते। रामेण क्रियते। रामः अदन इति क्रियां करोति। रामेण इयं क्रिया क्रियते। सत्यं। रामः अस्याः क्रियायाः कर्ता। कर्ता, doer. The doer of an action is this Ramah. Rama iti karta. Now, if we remove Rama, action is not possible. यदि कर्तारम् एव निष्कासयामः तर्हि वाक्यं न सिद्ध्यति। खादति, कः खादति इति विवक्षा अवशिष्यते। खादनस्य अथवा तद् अदनस्य क्रियायाः कृते कर्तुः आवश्यकता वर्तते। कः सः कर्ता? यः तां क्रियां करिष्यति सः रामः। अदन इति क्रियां सम्पादयितुं रामः साहाय्यं करोति। रामः एव नास्ति चेत् क्रिया न भविष्यति। मुख्यम् एकम् इदं कारकम्। अस्याः क्रियायाः सिद्ध्यर्थं रामस्य उपयोगः वर्तते। इयं क्रिया सिद्ध्यति कदा? यदा रामः तां क्रियां करोति। रामः अस्मिन् वाक्ये रामः अदन इति क्रियायाः सिद्ध्यर्थम् उपकारकः वर्तते। सः अस्ति, तस्मात् इयं क्रिया सम्पद्यते। का क्रिया? यशा अदन इति क्रिया। अस्याः क्रियायाः सिद्ध्यर्थं रामः इति उपकारकः। सत्यम्। इदानीं रामम् एकत्र स्थापयामः। रामः फलं खादति। फलं खादति। खादति इति इतोपि अदनक्रिया वर्तते। करेक्ट। अदन इति क्रियायाः सिद्ध्यर्थं sorry, adana किमर्थम्? अदनार्थं किम्? अदनं भक्षणं, भक्षणक्रिया। भक्षणक्रियायाः सिद्ध्यर्थं भक्षणक्रियां स्वीकुर्मः। तस्याः क्रियायाः सिद्ध्यर्थं फलम् इति उपयुज्यते। रामः खादति। किं खादति इति विवक्षा अवशिष्यते तत्र। अस्याः विवक्षायाः पूर्त्यर्थं
किमस्ति तत्र उत्तरं फलं खादति रामः खादति रामः फलं खादति भक्षणक्रिया वर्तते सा च सम्पाद्यमाना वर्तते रामेण रामः अदनक्रियां करोति रामः भक्षणक्रियां करोति रामः अस्याः क्रियायाः सिद्ध्यर्थम् उपयुज्यते उपयुक्तः वर्तते सत्यं तदा एव तस्याः क्रियायाः सम्पादनं भवति तदनन्तरं रामः फलं खादति फलमिति अपि तस्याः खादन भक्षणक्रियायाः सम्पादनार्थम् उपयुक्तः वर्तते सत्यं किं खादति फलं खादति केवलं रामः खादति इति अपि वाक्यम् अलं भवेत् किन्तु अग्रे फलं खादति अस्याः एव क्रियायाः सम्पादनार्थं to complete an action which is the eating फलम् इति अपि उपयुज्यते तदपि उपकारकं वर्तते this is helpful Rama is helpful for the action which is being performed by Rama eating तद्वदेव फलम् इति अपि उपयुज्यते तदपि साहाय्यकं वर्तते खादनस्य अदनस्य क्रियायाः सम्पादनार्थं सत्यं राम इति अस्माभिः दृष्टं यत् रामः भक्षणक्रियायाः सम्पादनार्थम् उपयुज्यते सः सहकारी वर्तते फलं खादति तस्मात् फलमपि भक्षणक्रियायाः सम्पादनार्थं साहाय्यकः वर्तते सत्यम् इदानीं रामः फलं हस्तेन खादति सा एव क्रिया वर्तते रामः इति साहाय्यकः वर्तते फलम् इति अपि साहाय्यकं वर्तते रामः फलं खादति हस्तेन खादति रामः फलं खादति रामः फलं हस्तेन खादति इदानीम् अत्र हस्त इति अयं यः पदार्थः वर्तते अयमपि भक्षणक्रियायाः सम्पादनार्थम् उपयुज्यते सत्यम् अयं हस्तः अपि तस्याः क्रियायाः सम्पादनार्थं साहाय्यं करोति समीचीनं यथा रामः भक्षणक्रियां सम्पादयति तस्याः क्रियायाः पूर्त्यर्थं सः उपयोगी वर्तते साहाय्यकः वर्तते तद्वत् फलम् इति अपि कश्चन पदार्थः खादन अथवा भक्षणक्रियायाः सम्पादनार्थं साहाय्यकः वर्तते तद्वदेव हस्तः अपि अस्याः क्रियायाः सम्पादनार्थं साहाय्यं करोति सत्यम् एतावता समीचीनं वर्तते स्थापयतु रामम् अन्यत्र स्थापयतु फलम् अन्यत्र स्थापयतु हस्तेन इति अपि अन्यत्र स्थापयतु रामः हस्तेन फलं खादति रामः हस्तेन फलं गृहे खादति गृहे खादति राम is eating a fruit with hand in home. Now, गृहे खादति रामः खादति फलं खादति हस्तेन खादति कुत्र खादति गृहे खादति where is he eating he is eating at his home. Now अत्र भक्षण इति क्रिया प्रचलत् वर्तते क्रिया प्रचलन्ती वर्तते यत् सः भक्षति खादति फलं खादति किन्तु अस्याः क्रियायाः सम्पादनार्थं कश्चन आधारः आवश्यकः या कापि क्रिया भवति अस्मिन् जगति सा कुत्रचित् भवति no matter what action takes place it has to have some type of support without support that action cannot take place balika nrityati
A girl dances, but where? She needs a stage. Pakshi dayate, khagah dayate. A bird flies, but where? So, in order to any action take place, we need a space which will support that particular action. भक्षण इति क्रिया प्रचलन्ती वर्तते. केन क्रियते सा क्रिया? रामेण क्रियते. रामः खादति, रामः फलं खादति. अस्याः भक्षणक्रियायाः सम्पादनार्थम् आधारः कः? अहं संस्कृतं पाठयामि. कुत्र पाठयामि? कः मम आधारः? अहम् अत्र तिष्ठामि, भवत्यः तत्र तिष्ठन्ति. अस्याः कश्चन आधारः वर्तते. अस्मिन् गृहे स्थित्वा अहं पाठयामि. पाठनस्य क्रियायाः आधारः इति अविनाशवर्यस्य गृहं वर्तते. सत्यम्. अस्याः क्रियायाः सम्पादनार्थम्, in order to have the completion of this particular action, this house is supporting, it is holding me. Correct. So, अस्याः भक्षणक्रियायाः यथा रामः साहाय्यकः, यथा फलं साहाय्यकः, यथा हस्तः साहाय्यकः, तथा इदं गृहम् अपि साहाय्यकम्. So, all these things, इमे पदार्थाः ये ये अस्माभिः दृष्टाः, रामः, फलं, हस्त, किञ्च गृहम्, इमे सर्वे पदार्थाः भक्षणक्रियायाः सम्पादनार्थं साहाय्यं कुर्वन्तः सन्ति. समीचीनम्. इदानीम् अस्याः क्रियायाः सम्पादनार्थं खादति इति मुख्या क्रिया. इदम् एतावता या आवलिः भवतीभिः कृता वर्तते, तत्र स्थापयतु. रामः आदौ, तदनन्तरं फलं, तदनन्तरं गृहं. रामः, फलं, हस्तः, गृहम् इति चत्वारः शब्दाः, चत्वारः पदार्थाः भवत्याः समीपे वर्तन्ते. क्रमेण स्थापयन्तु. खादति इति एका क्रिया वर्तते. तस्याः सम्पादनार्थम् इमे सर्वे पदार्थाः उपयुक्ताः. समीचीनम्. इदानीम् इमे ये सहायकाः अभूवन् अस्याः क्रियायाः सम्पादनार्थं, ते पदार्थाः उच्यन्ते कारक इति नाम्ना. What is कारक? These are the karakas. What are all the karakas? The doer of action, the one who performs that particular action, yah karoti. Yat kriyate means whatever he does, the one who does, whatever he does, with what he does. Third one is hastena khadati, with what he eats with hand. Yena karoti, yatra karoti, and where does he do? He eats fruit, he eats fruits with hand, he eats fruit with hand in whom? चत्वारः पदार्थाः दृष्टाः. These four things are helping to complete one particular action. The completion of that particular action is practiced or done by all these four things, whatever we have seen. Correct? So far so good, no doubt. इदं इमे साहाय्यकाः क्रियायाः सम्पादनार्थम् इमे एव कारक इति उच्यन्ते. Those who help to complete an action, they are called karaka. Or in Sanskrit, karoti iti karakam अथवा क्रियाजनकत्वं कारकत्वं, that which produces kriya. Produces, in other words, here we have to take that which helps in the completion of action.
Now, it's not necessary यत् सर्वदा इमे चत्वारः पदार्थाः एकस्मिन्नेव वाक्ये उपयुक्ताः भवेयुः। कदाचित् रामः खादति इति एतावता एव उक्त्वा अहं गमिष्यामि। रामः किं करोति? रामः खादति। फलं नास्ति तत्र निर्दिष्टं, हस्तः नास्ति निर्दिष्टः, किञ्च अधिकरणमपि निर्दिष्टं नास्ति। तत्तु वक्तुः विवक्षायां स्पीकर वांट्स टू मेंशन ऑब्जेक्ट, instrument or the location where the action is taking place, he may mention. यदि सः न इच्छति यत् अहं न वक्तुम् इच्छामि यत् कर्म किम् अस्ति, करण किम् अस्ति, तत् नाम किं खादति सः न वक्तुम् इच्छति, सः कदाचित् न वक्तुम् इच्छति यत् केन खादति, तत्तु वक्तुः विवक्षा। किन्तु इमे सर्वे अपि चत्वारः पदार्थाः क्रियायाः सम्पादनार्थम् उपयुक्ताः सन्ति, तस्मात् एषां कारक इति संज्ञा। Because they are helpful for the completion of action, they are called karaka. This much is clear. So far, no doubt. महोदय। हाँ? आम्। इदानीं सर्वासामपि क्रियायां सर्वासामपि क्रियाणाम् इमे रामः, फलं, किञ्च हस्तः, अधिकरणम्, इमे सामान्याः पदार्थाः ये उपयुक्ताः सन्ति, सहायकाः सन्ति। कासाञ्चन क्रियाणां किञ्चित् प्रकृतिः भिन्ना वर्तते, स्वरूपं भिन्नं वर्तते। देयर आर फ्यू एक्शंस, their nature itself is little bit different from these actions. So what are those? सामान्यतया वयं द्विधा विभक्तुं शक्नुमः, त्रिधा वस्तुतः। सामान्याः क्रियाः, किञ्च दानक्रिया, सर्वाः अपि क्रियाः एकः विभागः, अपरः विभागः दानक्रिया, तृतीया विभजन विभागः इति तृतीया क्रिया। As per the nature we are dividing actions, all actions together, then the giving, something is being given, or the charity, that type of action is one. Then the separation, where the separation takes place, yatra vibhagah bhavati सः तृतीयः भागः। सर्वासामपि क्रियाणां कृते इमे चत्वारः पदार्थाः सामान्येन उपयुज्यन्ते, किञ्च दानक्रियायाः कृते किञ्चित् इतोपि एकं सहायकं वर्तते। तत् किं? यथा रामः लक्ष्मणाय फलं यच्छति, रामः लक्ष्मणाय फलं यच्छति। अयं तु संस्कृतस्य विशेषः प्रयोगः, यदत्र चतुर्थी अथवा तत् विशिष्टं रूपम् उपयुज्यते वाक्यसिद्ध्यर्थं। लक्ष्मणाय फलं यच्छति, ददाति, राम गिव्स fruit to Lakshmana. Now Lakshmana is receiver, an action which is being taken place here is giving. दान इति क्रिया वर्तते, दान इति क्रिया वर्तते, दाता यह ददद् वर्तते सः अस्ति रामः, रामः ददाति यच्छति। स्वीकरोति कः? लक्ष्मणः। दानक्रिया एव प्रचलन्ती वर्तते, तस्याः दानक्रियायाः सिद्ध्यर्थं रामः उपयुक्तः, रामः साहाय्यकः। सत्यं, यतोहि सः एव क्रियां कुर्वन् अस्ति। दान इति क्रिया रामः कुर्वन् अस्ति, दान इति क्रियायाः सम्पादनार्थं लक्ष्मणः अपि साहाय्यकः वर्तते, लक्ष्मणः स्वीकुर्वन् वर्तते। रामः ददाति, लक्ष्मणः स्वीकरोति।
रामः ददाति, कः अपि न स्वीकरोति. If Rama gives, but there is no one to take or to receive, will that action be completed? No. यदि रामेण दानं दीयते, रामः ददाति, किन्तु तत्र स्वीकर्ता एव नास्ति कश्चन, क्रिया न सम्पाद्यते. अस्याः क्रियायाः, दान इति क्रियायाः सम्पादनार्थं यथा रामः साहाय्यकः तद्वदेव लक्ष्मणः अपि साहाय्यकः. किं ददाति, फलं ददाति, फलं ददाति, किं ददाति इत्यस्याः विवक्षायाः आदौ एव अस्माभिः विचारः कृतः वर्तते. किन्तु रिसीवर् इति अयम् अन्यः कश्चन विषयः वर्तते, यः क्रियायाः सम्पादनार्थं साहाय्यं करोति. समीचीनम्. आदौ अस्माभिः चत्वारः पदार्थाः दृष्टाः, रामः, फलं, तदनन्तरं हस्तः, तदनन्तरं गृहम्. अयं च पञ्चमः पदार्थः रिसीवर्, यः स्वीकरोति, यः स्वीकरोति, लक्ष्मणः. इदानीम् अयमेकः प्रयोगः. अग्रे सर्वम् अन्यत्र स्थापयन्तु. whatever we have seen, just keep it aside and just new sentence. रामः नगरात् बहिः गच्छति. रामः नगरात् विद्यालयं गच्छति. रामः नगरात् विद्यालयं गच्छति. So Rama goes to school from city. रामः नगरात् विद्यालयं गच्छति. अत्र गमन इति क्रिया वर्तते. कः करोति गमनक्रियां? रामः करोति गमनक्रियां. रामः गमनक्रियां करोति. कः करोति? रामः करोति. एवं गमनक्रियायाः सम्पादनार्थं के पदार्थाः अत्र आवश्यकाः? रामः आवश्यकः. कः गच्छति? रामः गच्छति. कं गच्छति? विद्यालयं गच्छति. गमनक्रियायाः सम्पादनार्थं विद्यालयमपि आवश्यकं वर्तते. तदनन्तरं कुतः गच्छति? फ्रॉम वेयर ही इज गोइंग? नगरात्. फ्रॉम सिटी टू स्कूल. देयर द गोइंग, दिस पर्टिकुलर एक्शन इज टेकिंग प्लेस. गमन इति क्रियायाः सम्पादनार्थं रामः आवश्यकः वर्तते, विद्यालयः आवश्यकः वर्तते, नगरम् इति अपि आवश्यकं वर्तते. गमनक्रियायाः सम्पादनार्थं रामः साहाय्यकः, विद्यालयः साहाय्यकः, तद्वदेव नगरम् इति अपि साहाय्यकम्. गमनक्रिया या अत्र अस्मिन् वाक्ये वर्तते सा सम्पाद्यमाना वर्तते एतैः सर्वैः अपि. रामः अपि साहाय्यकः, नगरं, विद्यालयम्, इमे सर्वे अपि साहाय्यकाः. अत्र रामः तु आदौ एव अस्माभिः दृष्टः, यतोहि सः एव कार्यं करोति. सः तु साहाय्यकः इति तु दृष्टम्. विद्यालयं गच्छति, गमनक्रियायाः सम्पादनार्थं विद्यालयः अपि आवश्यकः, तदपि दृष्टम्. कस्मात् गच्छति अथवा कुतः गच्छति इति इदं नूतनं वर्तते किञ्चित्. फ्रॉम वेयर ही गोज टू स्कूल? फ्रॉम सिटी ही गोज टू स्कूल. फ्रॉम सिटी. नगरात् इति अपि गमनक्रियायाः सम्पादनार्थं साहाय्यकम् अभूत्. डन. So far so good. This one will be the sixth factor in our list. The doer, then the thing which is expected, then third one is instrument, fourth one is adhikarana, the location, correct, fifth one is the receiver, and sixth one is this, from where the separation takes place. Two things are getting separated. Rama is getting separated from city. Rama is getting separated from city. So city is also helping in order to complete gamana kriya, to complete that particular action. Correct. Now
these 6 factors always help to complete one particular action. इमेव षट् पदार्थाः क्रियायाः सम्पादनार्थं साहाय्यकाः भवन्ति. इदानीं येषाम् एक सामान्य नाम दीयते एकं तद्वर्तते कारकम्. Those who help to complete action, ये क्रियायाः साहाय्यकाः भवन्ति तेषां कारक इति संज्ञा. लिखन्तु. ये क्रियायाः सम्पादनार्थं साहाय्यकाः भवन्ति ते कारक इति संज्ञां लभन्ते. Those who help to complete action are named as karaka. The definition. ये क्रियायाः सम्पादनार्थं साहाय्यकाः भवन्ति सहकारिणः सन्ति तेषां कारक इति संज्ञा. They are named as karaka. So how many karakas we have found so far? 6. Now, the common name is given as karaka. सामान्य नाम इति कारकम्. इदानीं प्रत्येकस्य एकं विशिष्टं नाम वर्तते. प्रत्येकम् एकं विशिष्टं नाम दीयते. यः करोति, यः रामः, सः कर्ता वर्तते. He is a doer. So just right in front of it, karta. Karta is what? A doer or the performer of action. More particularly, if you want to write, Rama was a doer of an action. Okay. Now, what was the action? Eating was the action. Bhakshana iti kriya asit. Bhakshana kriyayaha, what was the most desired object? Most desired thing. I want to eat. I want to eat, but what will I eat? Rama eats, but what does he eat? He eats fruit. So to complete that action, what did doer expect? भक्षण क्रियायाः सम्पादनार्थं रामेण अत्यन्तं किम् इष्टम्? कर्म फलम् इष्टम्. So that which is desired by doer or by performer of action is object. Or again, yat kartra क्रियायाः सम्पादनार्थं, यत् कर्ता क्रियायाः सम्पादनार्थं अतिशयेन इष्यते, अतिशयेन इष्यते, तत् कर्म इति उच्यते. तत् कर्म इति उच्यते. That which is desired most by a doer or by a performer of action to complete an action is called object, is called karma. This is how the definition in English we can put. That which is expected or desired the most to complete that particular action by a doer or by a performer of action is named as karma. Now remember that what the thing or the person who does that action is also karaka, and the object just now we have seen, that is also karaka. Karaka iti samanya nama, karta iti vishishtam nama, kincha karma iti api vishishtam nama. Idanim, the thing which is used as an instrument in order to complete that particular action, that is called karana karaka. That is called karana karaka.
So hand was used as an instrument. Hastah instrument रूपेण उपयुक्तः, instrument सहायक रूपेण उपयुक्तः, तदुच्यते करण. यत्र क्रिया अभूत, where the action took place, that location, the location of action, the support of action is called adhikarana. In the action of giving or charity, receiver, which was Lakshmana in our sentence, the receiver is called sampradana. Is called sampradana. And now, in the separation, that which does not move is called apadana. In the separation, in the action separation, that which does not move is apadana. Okay. Now, in our sentence, in our example, Rama was moving towards Vidyalaya, school, and he was moving from city. So, city was steady, city did not move, Rama moved. So, separation took place between Rama and city. Who moved? Rama moved. City remained as it is. Correct? कारकम इति किम? यत् क्रियायाः सिद्ध्यर्थम साहाय्यं करोति तत् कारकम. कति कारकाणि सन्ति? 6 कारकाणि सन्ति. ते कथं क्रियायाः सिद्ध्यर्थं संपादनार्थं साहाय्यं कुर्वन्ति तद्दृष्टम्. तेषां सामान्य नाम कारकं वर्तते तद्दृष्टम्. तेषां विशिष्टानि नामानि कर्ता, कर्म, करण, संप्रदान, तदनन्तरम् अधिकरणम्, अपादानम् इति विशिष्टानि नामानि दृष्टानि. समीचीनम्. एतावत् स्पष्टं वर्तते. इदानीं now I assume you know vibhaktis. You know vibhaktis prathama, dvitiya, tritiya, chaturthi, panchami, shashti, saptami. The doer which is karta will get tritiya vibhakti. Write down. Doer will get tritiya vibhakti. Karta, in front of it, write down tritiya vibhakti. Karma, द्वितीया विभक्ति. द्वितीया विभक्ति. करण, तृतीया विभक्ति. करण तृतीया. संप्रदान चतुर्थी. अपादान पंचमी. अधिकरण सप्तमी. Now, just quick. Now we have only 2 minutes. So the main thing which we are supposed to remember here. First, we decide what karaka it is in the subject, in statement. यदा कदापि एकं वाक्यं वयं वदामः, एकं वाक्यं रचयामः, एकस्मिन् वाक्ये यः कोऽपि पदार्थः उपयुज्यते, रामः वा भवतु, फलं वा भवतु, तद् हस्तः वा भवतु, यः कोऽपि पदार्थः वा भवतु, तस्य तस्मिन् वाक्ये स्थानं किम्? स्थानं किं नाम किं कारकत्वं वर्तते तस्य? केन रूपेण अयं पदार्थः क्रियायाः सिद्ध्यर्थम् उपयुज्यते तदवगन्तव्यम्. किम् अयं क्रियायाः कर्ता वर्तते, किम् अयं क्रियायाः कर्म वर्तते, किम् अयं क्रियायाः कृते करणरूपेण उपयुज्यते, किम् अयं रिसीवर् वर्तते, स्वीकर्ता वर्तते, किम् अयम् अपादानं वर्तते, किम् अयम् अधिकरणं वर्तते इति आदौ अवगन्तव्यम्. First we have to find out whether it is a doer of action, whether it is an object, whether it is an instrument or receiver, or the separation, in the separation which does not move, whether it is this or whether it is supporting an action. Once we find out that, then we assign them vibhakti.
If it is doer, then assign it is Tritiya Vibhakti. If it is object, then assigned with Dvitiya Vibhakti. So vibhaktis are given based on its karakatva, and not the vibhaktis will decide karaka. Karaka will decide which vibhakti I will take. If it is karta, he will say that I will take Tritiya Vibhakti. If it is karma, I will take Dvitiya Vibhakti. Sampradana, it will take Chaturthi Vibhakti. It is not that, oh, Chaturthi Vibhakti, therefore Sampradana. No. It is Sampradana, therefore Chaturthi Vibhakti. It is Adhikaran, therefore Saptami Vibhakti. So that's how the difference between Karaka and Vibhakti is maintained. Ayam eva Veda Karaka Vibhaktyoho.